श्रीविठ्ठलकवचम्। ओम अस्य श्रीविठ्ठलकवचस्तोत्रमहामन्त्रस्य श्रीपुरन्दरऋषिः श्रीगुरुः परमात्मा श्रीविठ्ठलो देवता अनुष्टुप् छन्दः श्रीपुण्डरीकवरद इति बीजं रुक्मिणीरमापतिरिति शक्तिः पाण्डुरङ्गेश इति कीलकं श्रीविठ्ठलप्रीत्यर्थे श्रीविठ्ठलकवचस्तोत्रजपे विनियोगः अतन्यासः ओं पुण्डरीकवरद इति अङ्गुष्ठाभ्यां नमः। ओं श्रीविठ्ठलपाण्डुरङ्गेश इति तर्जनीभ्यां नमः। ओं चन्द्रभागा सरोवास इति मध्यमाभ्यां नमः। ओं वज्रशक्तिदण्डधर इति अनामिकाभ्यां नमः। ओं कलवंशरः क्रांति इति कनिष्ठिकाभ्यां नमः। ओं येनान्तकृन्नामाद्ये इति करतलकरपृष्ठाभ्यां नमः। एवं हृदयादि षडन्यासः ध्यानं श्रीगुरुं विठ्ठलानन्दं परात्परजगत्प्रभुं त्रैलोक्यव्यापकं देवं शुद्धमत्यन्तनिर्मलं। सूत उवाच शिरो मे विठ्ठलः पातु कपोलौ मुद्गरप्रियः नेत्रयोर्विष्णुरूपी च वैकुण्ठो ज्ञानमेव च मुखं पातु मुनिसेव्यो दन्तपङ्क्तिः सुरेश्वरः विद्याधीशस्तु मे जिह्नां कण्ठं विश्वेशवन्दितः व्यापको हृदयं पातु स्कन्दौ पातु सुखप्रदः भुजो मे नृहरिः पातु करो च सुरनायकः मध्यं पातु सुराधीशो नाभिं पातु सुरालयः सुरवन्दः कटिं पातु जानुनी कमलासनः जङ्गे पातु हृषीकेशः पादौ पातु त्रिविक्रमः अखिलं च शरीरं मे पातां गोविन्दमाधवौ अकारो व्यापको विष्णुरक्षरात्मक एव च पावकः सर्वपापानामकाराय नमो नमः तारकः सर्वभूतानां धर्मशास्त्रेषु गीयते पुनातु विश्वभुवनान् ओंकाराय नमो नमः मूलप्रकृतिरूपाय महामाया च वैष्णवी तस्या बीजेन संयुक्तो यकाराय नमो नमः वैकुण्ठाधिपतिः साक्षात् वैकुण्ठपददायकः वैजयन्ती समायुक्तो विकाराय नमो नमः श्रात सर्वेषु तीर्थेषु पूतो यज्ञातिकर्मसु पावनो द्विजपङ्कीनां टकाराय नमो नमः वाहनं गरुडो यस्य भुजङ्गशयनं तथा वामभागे च लक्ष्मीश्च लकाराय नमो नमः नारदादिसमायुक्तं वैष्णवं परमं पदं लभते मानवो नित्यं वैष्णवं धर्ममाश्रितः व्याधयो विलयं यान्ति पूर्वकर्म समुद्भवाः भूतानि च पलायान्ते मंत्रोपासक दर्शनात् इदं षडक्षरं स्तोत्रं यो जपेत् ध्यान्वितः विष्णु सायुज्यम् आप्नोति सत्यं सत्यं न संशयः इति श्री पद्मपुराणे सूत शौनक संवादे विठ्ठल कवचम्।